केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिसृष्टुराद्या वहति विधिहुतं याः वीर्या च होत्री ये द्वे कालं विधत्त श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरित्येया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतवस्ताभिरष्टाभिरीशः। राजा स्वगतम् अयञ्च एवमाह ममापि काश्यपसुताम् अनुस्मृत्य मृगया विक्लवं चेतः। अयं विदूषकः एवमाह विदूषकः अपि एवं वदति। मम मृगया श्रान्तिः अतः विश्रान्तिः अपेक्षते इति। ममापि काश्यपसुताम् अनुस्मृत्य मृगया विक्लवं चेतः। ममापि काश्यपसुतां शकुन्तलाम् अनुस्मृत्य स्मृत्वा पुनः पुनः स्मृत्वा मृगया विक्लवं चेतः। मृगयया विक्लवं मृगयायाम् अनिच्छा। विक्लवं नाम अनिच्छा, श्रांति मृगया विक्लवं मृगया श्रांतियुक्तं चेतः मनः। मम मनः अपि मृगया विक्लवं वर्तते। मृगयायां विक्लवं श्रान्तम् अस्ति। तर्हि विदूषकः इव अहमपि मृगयाम् अधुना नेच्छामि। कुतः न नमयितुम् अदिज्यमस्ति शक्तो धनुरिदमाहितसायकं मृगेषु सह वसतिमुपेत्य यैः प्रियायाः कृत इव मुग्धविलोकितोपदेशः। न नमयितुम् अधिज्यम् अस्ति शक्तः धनुः इदम् आहितसायकं मृगेषु सह वसतिम् उपेत्य यैः प्रियायाः कृतः इव मुग्धविलोकितोपदेशः। अन्वयः कथम्? अधिज्यम् आहितसायकम् इदं धनुः मृगेषु नमयितुं न शक्तः यैः सहवसतिम् उपेत्य प्रियायाः मुग्धविलोकितोपदेशः कृतः इव। पुनः कथ्यते अधिज्यम् आहितसायकम् इदं धनुः मृगेषु नमयितुं न शक्तः यैः सहवसतिम् उपेत्य प्रियायाः मुग्धविलोकितोपदेशः कृतः इव। अधिज्यम् आरोपितज्यम् अधिकृता ज्या यस्य तत् अधिज्यम् धनुः इत्यस्य विशेषणम्। अधिज्यम् आरोपिता ज्या यस्य तत् आरोपितज्यम्। ज्या इत्युक्ते रज्जुः, धनुषः रज्जुः, सा आरोपिता वर्तते। आरोपितज्यं धनुः अधिज्यम् इत्युक्ते। आहितसायकं सन्धितबाणम् आरोपितबाणं योजितबाणं धनुः इत्यस्य विशेषणद्वयम्। अधिज्यम् आहितसायकं धनुः कीदृशमस्ति? ज्यायाः बन्धनं कृतमस्ति, पुनः बाणः अपि तत्र योजितः अस्ति। तादृशं धनुः
इदं धनुः इदं नाम पुरः दृश्यमानं स्वीयं धनु राज्ञः धनुः मृगेषु नमयितुं न शक्तः तद्धनुः द्वितीया एकवचनं बाणासनम् अथवा धनुः मृगेषु हरिणेषु नमयितुं नमनं कर्तुं बाणप्रयोगकाले धनुः नमनीयं भवति नमनं कर्तुं न शक्तः अस्मि अहम् असमर्थोऽस्मि मृगेषु आरोपयितुम् अहम् असमर्थोऽस्मि किमर्थं मृगेषु आरोपयितुम् असमर्थः मृगयायाम् इच्छा नास्ति तव इच्छा नास्ति आम् किमर्थम् इच्छा नास्ति मृगयार्थमेव खलु आगतः किमर्थम् इति चेत् यैः मृगैः सहवसतिमुपेत्य सहवासं प्राप्य शकुन्तलया सह मृगाः यैः मृगैः शकुन्तलया सह सहवासं प्राप्य प्रियायाः शकुन्तलायाः मुग्धविलोकितोपदेशः कृत इव मुग्धविलोकितस्य मुग्धविलोकनं मुग्ध नाम स्वभावमधुरं मुग्ध इत्युक्ते स्वभावमधुरं विलोकितं तस्य स्वभावमधुरस्य विलोकितस्य उपदेशः ज्ञापनम् अज्ञातस्य ज्ञापनम् उपदेशः इत्युच्यते तस्य उपदेशः कस्य विलोकितस्य कीदृशस्य विलोकितस्य स्वभावमधुरस्य मुग्धस्य स्वभावमधुरस्य विलोकितस्य विलोकितं नाम प्रेक्षणं हरिणप्रेक्षणं हरिणः पश्यति खलु इतस्ततः हरिणप्रेक्षणस्य उपदेशः कृतः इव कोऽर्थः अभिप्रायः कः अन्वयार्थः पुनः वक्तव्यः अभिप्रायः कः ममापि हरिणेषु बाणप्रयोगः कर्तुं नेष्यते किमर्थम् अरे एते हरिणाः यदा हरिणान् पश्यामि मम प्रियया सह एव वासं कुर्वन्ति शकुन्तलया सह एव वासं कुर्वन्ति वासं कुर्वाणाः ते हरिणाः मुग्धविलोकनं कथं नाम मधुरवीक्षणं स्वभावमधुरवीक्षणे हरिणाः उपमीयन्ते सर्वत्र हरिणस्य दर्शनं हरिणाक्षी इति उच्यते खलु हरिणस्य दर्शनं तथा प्रसिद्धमस्ति स्वभावमधुरं भवति तेषां दर्शनं एते हरिणाः समीपवासकारणात् शकुन्तलां प्रति मुग्धदर्शनं मुग्धविलोकितम् उपदिष्टवन्तः इव भाति दर्शने सति यदा यदा हरिणान् पश्यामि ओ मम प्रियायाः कृते एते उपदेशं कृतवन्तः कस्य उपदेशं मुग्धविलोकितस्य उपदेशं कृतवन्तः इति भाति कः काव्यार्थः कः अत्र एवं कथनेन काव्यार्थः कः उन्नीयते शकुन्तलायाम् आत्मनः अनुरागः इति एकः विषयः प्रियायाः सम्बन्धम् आनयति शकुन्तलायाः सम्बन्धम् आनयति शकुन्तला प्रिया प्रियायाः कृते उपदेशं कृतवन्तः तर्हि तेषाम् उपरि बाणप्रयोगः साधुः वा न साधुः इति एकः विषयः किञ्च प्रेयस्याः शकुन्तलायाः हरिणनेत्रसदृशनेत्रवत्वं सूच्यते अनेन यथा हरिणानां नेत्रे तथा शकुन्तलायाः इति शकुन्तला हरिणाक्षी हरिणस्य अक्षिणी इव अक्षिणी हरिणाक्षी अस्ति
मृगाक्षी अस्ति इत्यपि अनेन सूचितः। अयं काव्यार्थः। ततः मुग्धविलोकितोपदेशः कृत इव इति कथनेन सः अभिप्रायः अत्र उन्नीतः भवति। एवं अस्तु। न नमयितुम् इत्यत्र नमु प्रक्वत्वे शत्वे इति धातुः। नमु प्रक्वत्वे शत्वे तुमुन् प्रत्ययान्तं रूपं नमयितुम् इति। निजन्तात् नमयितुं नमति नमितुं शुद्धधातोः तुमुन् नमितुम् इति भवति। अत्र धनुः नमयितुम्, अतः निजन्तात् नम धातोः निजन्तात् तुमुन् नमयितुम् इति रूपम्। अधिज्यम् अधिगता जा यस्मिन् तत् अधिज्यम्। कः समासः? बहुरी। अस्मि जानन्ति शक्तः। धनुः सकारान्त नपुंसकलिङ्गशब्दः धनुःशब्दः। धनुः धनुषी धनूंषि, धनुः धनुषी धनूंषि। अत्र धनुः इति द्वितीयैकवचनम्, इदं द्वितीयैकवचनम्। आहितसायकम्, आहितः सायकः यस्मिन् तत् आहितसाहिकम् आहितसायकं धनुः। सायकः इत्युक्ते सायकः बाणः शरः मृगेषु हरिणेषु। सहवसतिं सहवासम् इत्यर्थः। सहवसतिम् उपेत्य उपसर्गपूर्वक इन् गतौ धातु लेप् प्रत्ययान्तं रूपम् उपेत्य। यैः प्रियायाः कृतः इव मुग्धविलोकितोपदेशः। कथं समासः? मुग्धानां विलोकितानि मुग्धविलोकितानि। मुग्धविलोकितानाम् उपदेशः मुग्धविलोकितोपदेशः। मुग्धशब्दस्य स्वभावमधुरं स्वभावसुन्दरम् इत्यर्थः। विलोकितम् इत्यस्य विशेषणं। विलोकितं नाम दर्शनं दृष्टिः। उपदेशः अज्ञातज्ञापनम् आद्योच्चारणम् इति उच्यते खलु। अज्ञातज्ञापनम् आद्योच्चारणमपि तदेव खलु। अत्र उत्प्रेक्षालङ्कारः काव्यलिङ्गालङ्कारश्च वर्तते। उत्प्रेक्षालङ्कारः संभावना स्यात् उत्प्रेक्षः। उपदेशः कृत इव, वस्तुतः उपदेशः न कृतः, किन्तु उपदेशः कृत इव इति ऊहते, संभावयति। प्रियायाः कृते मृगाः उपदेशं कृतवन्तः इव इति। उपदेशं न कृतवन्तः, तेषां दर्शनं हरिणाः तथा पश्यन्ति नेत्राभ्यां। हरिणाः यथा पश्यन्ति तथैव प्रियं एषा अपि प्रिया अस्य दुष्यन्तस्य प्रिया शकुन्तला अपि दृश्यते। नाम तत् सादृश्यमस्ति दर्शने। अत एव कवयः हरिणाक्षी इति वदन्ति। अतः सादृश्यमेव, न तु साक्षात् हरिणाः आगत्य शकुन्तलां प्रति एवम् अवलोकनीयम् एवं विलोकनीयम् इति न पाठितवन्तः, किन्तु पाठितवन्तः इव इति संभावना क्रियते। तस्मात् उत्प्रेक्षालङ्कारः। तेन काव्यसौन्दर्यमायाति। उत्प्रेक्षया काव्यसौन्दर्यमायाति। किं तत् सौन्दर्यमिति पूर्वमुक्तम्। अरे उपदेशं यः कृतवान् तस्य उपरि बाणप्रयोगः कर्तुं शक्यते। शकुन्तला मम प्रिया, तर्हि प्रियां प्रति उपदेशं कृतवन्तः हरिणाः, तर्हि तेपि आदरपात्रं भवन्ति। मम प्रियायाः उपदेशकर्तारः इति कारणात् तेषाम् उपरि बाणप्रयोगः कर्तुं मम मनः नेच्छति
इति काव्यार्थः यः अस्ति तम् अर्थं पुष्णाति अयम् उत्प्रेक्ष्य अलङ्कारः। एवं काव्यलिङ्गालङ्कारोऽपि अस्ति। काव्यलिङ्गं नाम समर्थनीयस्य अर्थस्य काव्यलिङ्गं समर्थनम। जिस अर्थ समर्थनीय होता है उसको दूसरा अर्थ लेकर, कारण लेकर समर्थन किया जाए तो काव्यलिंग अलंकार होता है। अत्र समर्थनीयः अर्थः भवति, अरे किमर्थं भवान् मृगाणाम् उपरि धनुः नमयितुं न शक्नोति? मृगयार्थमेव आगतः भवान्, मृगयार्थम् आगतः अहं तथापि धनुः नमयितुं न शक्तः इति वदति। तत्र समर्थनम् अपेक्षते। किमर्थं धनुः नमयितुम् अशक्तः? तर्हि समर्थनम् अपेक्षते। तस्य समर्थनं क्रियते उत्तरार्धेन। यैः ये हरिणाः प्रियायाः सहवसतिम् उपेत्य उपदेशं कृतवन्तः इव इति, ते उपदेशं कृतवन्तः इव सन्ति। तेषां दर्शने मम एवं भाति, मम प्रियायाः कृते मुग्धविलोकितस्य उपदेशं कृतवन्तः एते इति भाति। अतः अहम् एतेषाम् उपरि बाणप्रयोगं कर्तुं न शक्नोमि इति समर्थनं कृतम् उत्तरार्धेन। तस्मात् काव्यलिङ्गालङ्कारोऽपि अस्ति। विदूषकः राज्ञः मुखं विलोक्य अत्र भवान् किमपि हृदये कृत्वा मन्त्रयते, अरण्ये मया रुदितमासीत् भो। अरे अत्र भवान् किमपि हृदये कृत्वा मन्त्रयते, स्वगतं वदन्नस्ति खलु, सम्यक् न शृणोति, सः किमपि मर्मरिङ्ग् इति उच्यते खलु, किमपि आत्मनि एव कथयन्नस्ति स्वगतम्। अतः विदूषकः कथयति, राज्ञः मुखं विलोक्य, अरे अत्र भवान् किमपि हृदये कृत्वा मन्त्रयते, हृदये किमपि विचिन्त्य भाषमाणः अस्ति भवान्। अरण्ये मया रुदितमासीत्, अरण्ये मया रोदनमेव कृतं। भवान् अन्यत् किमपि वदति, अरे मम क्लेशं भवान् नावगच्छति इति आशयः। अहम् अद्य विश्रान्तिं स्वीकरोमि इति खलु उक्तवान्। मम किं मृगयार्थं मया आगन्तुं न शक्यते, अवश्यं विश्रान्तिः स्वीकरणीया एव इत्युक्ते सति स्वगतेन किमपि वदन् वक्तुमारब्धः राजा। तदा विदूषकः अवोचत्, अरे भवान् किमपि हृदये संस्थाप्य वदन्नस्ति भो, अन्यदेव किमपि भाषमाणः अस्ति। मम परिस्थितिं चिन्तयतु, अरण्ये मया रुदितमासीत्, यः रोदनमेव कृतं, तत् उक्तं खलु, कथं मृगाणां पृष्ठतः धावनं कृतं, अरण्यादरण्यं प्रति धावनमेव कृतं तत्र। अतः महान् क्लेशः तत्र मया अनुभूतः आसीत् इति विदूषकः सः एतस्य स्वगतभाषणम् ईषदिव शृण्वन् अन्यदेव किमपि भाषमाणः अस्ति, मम विषये भवान् न चिन्तयति इति तदर्थम् उक्तवान्, मया रुदितमासीत् भो राजा सस्मितं। अरे किमन्यत्, अनतिक्रमणीयं मे सुहृद्वाक्यमिति स्थितोऽस्मि। अरे अन्यत् किं भो, मे सुहृद्वाक्यम् अनतिक्रमणीयम् इति स्थितोऽस्मि। अहमत्रैव अस्मि, भवता उक्तं वाक्यं श्रुत्वा स्थितोऽस्मि। उक्तं वाक्यं श्रुतवान् इत्युक्ते मम सुहृद् भवान् उक्तवान् इति कृत्वा तत् अनतिक्रमणीयं नातिक्रमणीयं, तत् तिरस्कृत्य न गन्तव्यम् इति श्रुत्वा अत्रैव स्थितोऽस्मि। अतः भवतः वचनम् अहं गृहीतवान्, स्वीकृतवान्, ऐ रिसीव्ड् इति, तत् तिरस्कृतवान् इति न चिन्तयतु भो विदूषकः। हरि समीचीनं, चिरञ्जीव राजानं प्रति इति। अस्तु तर्हि अनुमतिः दत्ता इत्यर्थः, विरामं स्वीकर्तुम् अनुमतिः दत्ता इति। तर्हि चिरञ्जीव इति उक्त्वा सः गन्तुमिच्छति विश्रान्तिं स्वीकर्तुं। तथा राजा वदति, वयस्य तिष्ठ तिष्ठ,
सावशेषं मे वचः मम वचनं न समाप्तम् इतोपि वक्तव्यमस्ति सावशेषम् अवशेषसहितमस्ति मम वचः मम वचनं इत्युक्ते मम भाषणं पूर्णं न जातम् अपूर्णमेव किम् अस्ति आज्ञापयतु भवान् विदूषकः वदति भवान् आज्ञापयतु इतोपि किं वक्तव्यमस्ति विश्रान्तेन भवता ममापि अनायासे कर्मणि सहायेन भवितव्यम् विश्रान्तिं स्वीकृत्य भवान् ममापि अनायासे कर्मणि सहायेन भवितव्यं ममापि आयास निवृत्त्यर्थं भवान् सहायः भवेत् अहमपि आयासितः अस्मि मम आयासः अन्यः किन्तु तस्य आयासस्य परिहारः कथम् इति अहम् एतावता उपायं न जानामि तत्र भवतः साहाय्यम् अपेक्षते तत् किमिति नोद्घाटितवान् आयासस्य कारणं किम् तस्य परिहारार्थं भवान् इति स्पष्टतया नोक्तवान् तथापि तस्य गूढः अर्थः अयं भवति भवान् विश्रान्तिं स्वीकृत्य मम आयासनिवृत्तौ अपि साहाय्यम् आचरति भवतः आयासनिवृत्तौ अहं साहाय्यम् आचरितवान् विश्रान्तिं स्वीकरोतु इति अनुमतिं दत्तवान् ममापि भवान् विश्रान्तिं स्वीकरणानन्तरं साहाय्यम् आचरतु विदूषकः ओ किं मोदकखण्डिकायां तेन हि अयं सुगृहीतः क्षणः मोदकखण्डिकायां किं मोदकखण्डिका इत्युक्ते मोदकभक्षणे साहाय्यम् अपेक्षते वा ओ तर्हि अहं सिद्धः एव अयं सुगृहीतः क्षणः ओ तर्हि अयं समीचीनः अवसरः अवश्यं साहाय्यम् आचरामि इत्यर्थः राजा यत्र वक्ष्यामि तब बताएंगे इति मोदकखण्डिकायां वा अन्यस्मिन् विषये वा इति तदा अनन्तरं वक्ष्यामि कः कोऽत्र भोः प्रविश्य कः अत्र भोः इति वदति तदा दौवारिकः नाम द्वारपालकः प्रविश्य प्रणम्य आज्ञापयतु भर्ता राजा तस्य दौवारिकस्य नाम रैवतक इति रैवतक सेनापतिस्तावद् आहूयताम् सैन्यसमेतः खलु मृगयार्थमागतो वर्तते राजा तत्र सेनापतिम् आह्वयतु इति दौवारिकं सूचयति तथा इति निष्क्रम्य सेनापतिना सह पुनः प्रविश्य सः सेनापतिम् आहूतवान् दौवारिकः एषः आज्ञावचनोत्कण्ठो भर्ता इतो दत्तदृष्टिः एव तिष्ठति उपसर्पतो आर्यः दौवारिकः सेनापतिं प्रति वदति एषः आज्ञावचनोत्कण्ठः भर्ता इतः दत्तदृष्टिरेव तिष्ठति आज्ञावचने उत्कण्ठितः भर्ता राजा इतः दत्तदृष्टिरेव तिष्ठति नाम भवतः आगमनप्रतीक्षायामेव अस्ति भवान् आगच्छतु इति सेनापतिं प्रति वदन् दौवारिकः सेनापतिं राज्ञः समीपम् आनयति सेनापतिः राजानम् अवलोक्य दृष्टदोषापि स्वामिनी मृगया केवलं गुणः एव संवृत्ता एतत् श्वः सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतं भुवन भाषा संस्कृतं भवन भाषा संस्कृतं भरत भुवि परिलसित काव्य मनोज्ञ भाषा